रामायणं बालकाण्डं अथ चतुर्दशः सर्गः अथ संवत्सरे पूर्णे तस्मिन् प्राप्ते तुरंगमे सरयाश्चोत्तरे तीरे राज्ञो यज्ञोऽभ्यवर्तत ऋष्यशृङ्गं पुरस्कृत्य कर्मा चक्रुर्दिजर्षभः अश्वमेधे महायज्ञे राज्ञोऽस्य सुमहात्मनः कर्म कुर्वन्ति विधिवत् याजका वेदपारगः यथाविधि यथान्यायं परिक्रामन्ति शास्त्रतः प्रवर्ग्यं शास्त्रतः कृत्वा तथैवोपसदं द्विजः चक्रुश्च विधिवत् सर्वमधिकं कर्म शास्त्रतः अभिपूज्य तदारिष्टः सर्वे चक्रुर्यथाविधि प्रातः सवनपूर्वाणि कर्माणि मुनिपुङ्गवः इन्द्रश्च विधिवद्दत्तो राजा चाभिषुतो नगः माध्याह्नदिनं च सवनं प्रावर्तत यथाक्रमम् तृतीयसवनं चैव राज्ञोऽस्य सुमहात्मनः चक्रुस्ते शास्त्रतो दृष्ट्वा यथा ब्रह्मानपुङ्गवः आह्वयाञ्चक्रिरे तत्र सक्रादीन् विबुधोत्तमान् ऋष्यशृङ्गादयो मन्त्रैः शिक्षाक्षरसमन्वितैः गीतिभिर्मधुरैः स्निग्धैर्मन्त्राहानिर्यथाहतः हूतारो ददुराबाह्य हविर्भागान् दिवौकसाम् न चाहूतमभूत्तत्र स्खलितं वा न किञ्चन दृश्यते ब्रह्मवत्सर्वं क्षेमयुक्तं हि चक्रिरे न त्वेषः सुशान्त्रो वा क्षुदितो वा न दृश्यते न विद्वान् ब्राह्मणः कश्चिन् नासातानुचरस्तथा ब्राह्मणा भुञ्जते नित्यं नाथवन्तश्च भुञ्जते तापसा भुञ्जते चापि श्रमणाश्चैव भुञ्जते वृद्धाश्च व्याधिताश्चैव स्त्रीबालाश्च तथैव च अनिशं भुञ्जमानानां तृप्तिरुपलभ्यते दीयतां दीयतामन्न वासांसि विविधानि च इति संचोदितास्तत्र तथा चक्रूरणैकशः अन्नकूटाश्च दृश्यन्ते बहवः पर्वतोपमः दिवसे दिवसे तत्र सिद्धस्य विधिवत्तदा नानादेशादनुप्राप्तः पुरुषः स्त्रीगणास्तथा अन्नपानिः सुविहितास्तस्मिन् यज्ञे महात्मनः अन्नं हि विधिवत्स्वादु प्रशंसन्ति दिजर्षभः अहो तृप्तः स्म भद्रं ते इति शुश्राव राघवः स्वालङ्कृताश्च पुरुषा ब्राह्मणान् पर्यवेशयन् उपासन्ते च तान्यन्ये सुमृष्टमणिकुण्डलः कर्मान्तरे तदा विप्रा हेतुवादान् बहूनपि प्राहुः सुवाग्मिनौ धीरः परस्परजिगीर्षया दिवसे दिवसे तत्र संस्तरे कुशलादिजः सर्वकर्माणि चक्रुस्ते यथा शास्त्रं प्रचोदितः न षडङ्गविदत्रासीन्नाव्रतो न बहुश्रुतः सदस्यास्तस्य वैराग्यो नावादकुशलो द्विजः प्राप्ते युप्रच्छये तस्मिन् षड्वैल्वः खादिरस्तथा तावन्तो विल्वसहितः पर्णिनश्च तथा परे श्लेष्मातकमयोदिष्टो देवदारुमयस्तथा द्वावेत्र तत्र विहितो बाहुव्यस्तपरिग्रहो कारितः सर्व एवैते शास्त्रज्ञे यज्ञकोविदैः शोभार्थं तस्य यज्ञस्य काञ्चनालङ्कृता भवन् एकविंशतियूपास्ते एकविंशत्यरत्नयः वासोभिरेकविंशद्भिरैकैकं समलङ्कृतः विन्यस्ता विधिवत् सर्वे शिल्फिभिः सुकृतदृढः अष्टास्त्रयः सर्वम् एव श्लक्षणरूपसमन्वितः आच्छादितास्ते वासोभिः पुष्पैर्गन्धैश्च पूजितः सप्तर्षयो दीप्तिमन्तो विराजन्ते यथा दिवि इष्टकाश्च यथान्यायं कारिताश्च प्रमाणतः चितोऽग्निब्राह्मणैस्तत्र कुशलैः शिल्पकर्मणि न चित्यो राजसिंहस्य सञ्चितो कुशलैः द्विजैः गरुडो रुक्मपक्षो वै त्रिगुणोऽष्टादशात्मकः नियुक्तास्तत्र पशवस्तत्तदुद्दिश्य दैवतम् ऊरगः पक्षिणश्चैव यथा शास्त्रं प्रचोदितः शामित्रे तु हयस्तत्र तथा जलचराश्च ये ऋषिभिः सर्वमेवैतन् नियुक्तं शास्त्रतस्तदा पशूनां त्रिशतं तत्र युपेषु नियतं तदा अश्वरत्नोत्तमं तत्र राज्ञो दशरथस्य
कौशल्यातम हयम तत्र परिचर्यम समन्ततः कृपाणैविंस सारेणम त्रिभिः परमया मुदा पतत्रेणाम तदा सार्धम सुस्थितेन च चेतसा अवसद रजनीमेकं कौशल्या धर्मकाम्यया होताद्धयुस्तथोद्गाता हस्तेन समयोजयन् महिष्या परिवित्यार्थं वावातामा परां तथा पतत्रेणस्तस्य वपा मुद्धाताय नियतेन्द्रियः ऋत्विक् परमसंपन्नः श्रपयामास शास्त्रतः धूमगन्धं वपायास्तु जिघ्रति स्म नराधिपः यथा कालं यथा न्यायं निर्नूदन् पापमात्मनः हयश्य यानि चांगानि तानि सर्वाणि ब्राह्मणः अग्नो प्राप्स्यन्ति विधिवत् समस्तः षोडशर्तिजः प्लक्षशाखासु यज्ञानां अन्येषां क्रियते हविः अश्वमेधस्य यज्ञस्य वैतसो भाग इष्यते त्रहोश्वमेधः संख्यातः कल्पसूत्रेण ब्राह्मणैः चतुष्टो मम हस्तस्य प्रथमं परिकल्पितम् उक्त्वं द्वितीयं संख्यात मतिरात्रं तथोत्तरं कारितास्तत्र बहवो विहितः शास्त्रदर्शनात् ज्योतिष्टोमायुषे चैव मतिरात्रौ च निर्मितौ अभिजिद्विश्वजिच्चैव माप्तोर्यामो महाक्रतुः प्राचीं होत्र ददौ राजा दिशं स्वकुलवर्धनः अध्वर्यवे प्रतीचीं तु ब्रह्मणे दक्षिणां दिशम् उद्गात्रे तु तथोदीचीं दक्षिणैषा विनिर्मिता अश्वमेधे महायज्ञे स्वयंभूविहिते हि पुरा क्रतुं समाप्य तु तदा न्यायतः पुरुषर्षभः ऋत्विग्भ्यो हि ददौ राजा धरां तां कुलवर्धनः एवं दत्त्वा प्रहिष्टोऽभूत् श्रीमानिक्ष्वाकुनन्दनः ऋत्विजस्तु ब्रुवन् सर्वे राजानां गतकिल्विषम् भवानेव महिम कृष्णामेको रक्षितुमर्हति न भूम्या कार्यमस्माकं न हि सक्तः स्म पालने रतः स्वाध्याय करणे वयं नित्यः हि भूमिप निष्क्रयाम किञ्चिदेवेह प्रयच्छतु भवानिति मणिरत्नं सुवर्णं वा गावो यद्वा सुमुद्यतं तत्प्रयच्छ नृपश्रेष्ठ धरण्या तु प्रयोजनम् एवमुक्तो नरपतिर्ब्राह्मणैर्वेदपारगैः गवां शतसहस्राणि दश तेभ्यो ददौ नृपः दशकोटिं सुवर्णस्य रजस्तस्य चतुर्गुणं ऋत्युग्जस्तु ततः सर्वे प्रददु सहितावशु ऋष्यशृङ्गाय मुनये वसिष्ठाय च धीमते ततस्तेनायतः कृत्वा प्रभिभागं द्विजोत्तमः सुप्रीतमनसः सर्वे प्रत्युचुर्मुदिताभृशम् ततः प्रसर्पकेभ्यस्तु हिरण्यं सुसमाहितः जाम्बूनदं कोटिसंख्यं ब्राह्मणेभ्यो ददौ तदा दरिद्राय द्विजायाथ हस्ताभरणमुत्तमं कस्मैचिद्याचमानाय ददौ राघवनन्दनः ततः प्रीतेषु विधिवद्विजेषु द्विजवत्सलः प्रणामामाकरोत्तेषां हर्षव्याकुलतेन्द्रियः तस्य शेषोतः विविधः ब्राह्मणैः सुमुदाहृतः उदारस्य नृवीरस्य धरण्यं पतितस्य च ततः प्रीतमनाराजा प्राप्य यज्ञमनुत्तमं पापामहं स्वर्णयनं दुस्तरं पार्थिवर्षभिः ततो ब्रवीदृश्यसिंहं राजा दशरथस्तदा कुलस्य वर्धनं तत्तु कर्तुमर्हसि सुब्रत तथेति च स राजानामुवाच द्विजसत्तमः भविष्यन्ति सुता राजं चत्वारस्ते कुलद्वहः स तस्य वाक्यं मधुरं निशम्य प्रणम्य तस्मै प्रयतो नृपेन्द्रः जगामहर्षं परमं महात्मा तमृष्य श्रृङ्गं पुनरप्युवाच इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे चतुर्दशः सर्गः।